नमः सर्वेभ्यः सुप्रभातम्। अद्य मया यत् संशोधनपत्रं तत्र पठितं तत् पत्रं गणे स्थापयामि। परम श्रद्धेयाः अध्यक्षवर्याः विभिन्नप्रान्ततः समागताः वेदवेत्तारः वैदिकविद्वांसः वेदानुरागिणः भ्रातरः भगिन्यश्च वैदिकछात्राश्च अद्य त्रिदिवसीय वैदिक संगोष्ठ्यां श्री सांदीपनि वेद विद्या प्रतिष्ठान उज्जैन एवं गोविंदगिरि वेद विद्यालय वाघोड़िया इत्यनयोः संयुक्तोपक्रमे वैदिक संगोष्ठ्याम् अहं वेदेषु पर्यावरणम् इति विषयोपरि मे विचारान् प्रकटयिष्यामि। प्रप्रथमं वेदस्य कोऽर्थः का च व्युत्पत्तिः तर्हि विद धातुतः वेद शब्दः समुत्पन्नः। विद ज्ञाने घञ् प्रत्यय कृते संभवति वेद शब्दः। अतएव उक्तमस्ति यत् ये हि धर्मादि पुरुषार्थ चतुष्टयोपायाः प्रदर्शिताः सन्ति ते एव वेदाः सन्ति। वेद्यन्ते ज्ञाप्यन्ते धर्मादि पुरुषार्थ चतुष्टयोपाया येन स वेदः। सायणाचार्यैः वेदानां ज्ञानात्मक ऐश्वर्यं ज्ञात्वा लक्षितं यत् अभिलषित पदार्थस्य प्राप्तिः अनिष्ट परिहारस्य अलौकिकोपायाः यस्मिन् ग्रन्थे प्रदर्शिताः सन्ति ते वेदाः सन्ति। यथा उक्तम् इष्ट प्राप्तिः अनिष्ट परिहारयोः अलौकिकमुपायं यो ग्रन्थो वेदयति स वेदः। आचार्य लोगाक्षि भास्करेण दार्शनिक दृष्ट्या उक्तं यत् अपौरुषेयं वाक्यं वेदः। भारतीय मतानुसारं वेदस्य वाणी सृष्टिक्रमात् प्राग् वेदवाणी वर्तते। यथा यो ब्रह्माणं वेदधाति पूर्वं यो वेदांश्च प्रहिणोति तस्मै कथनस्य तात्पर्यं विश्वसंस्कृतेः उद्गमस्रोतः वेद एव वर्तते, तत्र अत्युक्तिर्नास्ति। अधुना पर्यावरणं नाम किम्? पर्यावरणस्य व्याख्या का? तस्य शब्दस्य कोऽर्थः इति अस्माभिः विचार्यते चेत् परि उपसर्गपूर्वकम् आवरणं, परि अर्थात् परितः, आवरणम् अर्थात् यत् किमपि अस्माकं परितः यत् पदार्थः आच्छादनं वा पदार्थः कथनस्य तात्पर्यम् आसमन्तात् यत् किमपि अस्माभिः विलोक्यते तदेव पर्यावरणम् अस्ति। तर्हि प्रकृत्यां यं कमपि पदार्थं परिलक्षितम् अस्ति यथा वायुः, जलं, पृथ्वी, वृक्षाः, क्षुप् प्राणिनः, जीवजन्तवः इत्यादि सर्वाणि वस्तूनि आगच्छन्ति। आङ्ग्लभाषायां एन्वायरमेंट अर्थात पर्यावरणं तस्यार्थः चेम्बर्स 28th सेंचुरी डिक्शनरी मध्ये उक्तं यत् विकासः वा वृद्धिः प्रभावितकरणयोग्या या परिस्थितिः सैव पर्यावरणम् इत्युच्यते। पर्यावरण विषये संयुक्त राष्ट्रीय पर्यावरण संस्था यूनेप तस्याः अधिकारिभिः उक्तं यत् एचिम स्टेनरेण उक्तं यदि स्वभाषणे स्वलेखे तेन उक्तमस्ति यत् पर्यावरणस्य समस्या अति गंभीरा अस्ति। यदि तस्याः पर्यावरणजनित समस्यायाः समाधानं न क्रियते तदा विकासशील देशे लक्षपरिमितानां जनानां जीवनं भयग्रस्तं, हानिग्रस्तं, रोगग्रस्तं, अर्धमृतवत् भविष्यति। पर्यावरणेन जैविक एवं अजैविक घटकं परस्परम् अन्योन्य क्रियाकरणेन घटकम् असन्तुलितं भवति। तदा सम्पूर्ण पर्यावरणम् असन्तुलितं भवति। अधुना वेदेषु पर्यावरणस्य उल्लेखः कुत्र अस्ति एवं रक्षाविषये किम् उक्तमस्ति इति अस्माभिः क्रमशः विलोक्यते। वैदिक ऋषयाः सहस्रवर्ष प्राग् मानवजीवनस्य कल्याणार्थे पर्यावरणस्य महत्त्वं तस्य रक्षार्थं कृतयत्नाः आसन्। तैः ऋषिभिः
परोक्षरूपेण वा प्रत्यक्षरूपेण पर्यावरणस्य सर्वपदार्थस्योपरि विवरणं दत्तम् आसीत्। न केवलं पर्यावरणस्य उपरि विवरणं प्रदत्तम् आसीत्, किन्तु तस्य पर्यावरणस्य रक्षार्थं समाजस्य पर्यावरणदूषणनियन्त्रणार्थं किं कर्तव्यं तदपि समाजेभ्यः सूचितम् आसीत्। अधुना वैदिकपर्यावरणे भूमेः पर्यावरणं वा पृथ्वी। वैदिकऋषयः इयं भूमिः ईश्वरस्वरूपा अस्ति ते स्वीकृतवन्तः आसन्। इयं भूमिः वा इयं पृथ्वी पर्यावरणस्य रक्षणार्थं पूजाकरणार्थम् इयं भूमिः पर्यावरणस्य रक्षापूजार्थम् अविभाज्य अङ्गं ते स्वीकृतवन्तः आसन्। उक्तं च अथर्ववेदे एकस्मिन् अतिप्रसिद्धं पृथ्वीसूक्तं विद्यते। तस्मात् सूक्तात् एकः मन्त्रः पृथ्वीसूक्तकृते उक्तमस्ति यथा यत्ते मध्यं पृथिवी यच्च नभ्यं याश्च ऊर्जस्वन्तः सम्बभूवुः तासु नो ध्येयेभिः न पवस्व माता भूमिः पुत्रो अहं पृथिव्याः। ऋषिभिः इयं पृथ्वी मातृरूपेण स्वीकृता अस्ति। पर्जन्यः पिता स उ न पिपर्तु। पर्जन्यः पिता वर्तते, इयं भूमिः इयं माता, पुत्रो अहं पृथिव्याः। भूमि शब्दस्य पर्यायवाची शब्दः गृहीतोऽस्ति। भूमिः अर्थात् भूजनने। जन्मार्थ धात्वर्थः व्युत्पत्ति यथा भवन्ति अस्मिन् भूतानि इति भूमिः। यस्यां भूतानि जायन्ते सा भूमिः अर्थात् प्राणिनां जन्म यस्योपरि भवति सा भूमिः वा यस्याः कारणेन प्राणिमात्राणां जन्म जायते सा भूमिः जन्मदात्री इयं भूमिः अस्ति। अतः कथनम् उचितमस्ति यद् ऋषेः वैदिक ऋषेः यत् अहं पुत्रो पृथिव्याः प्रथनात् पृथ्वी इत्याहुः। इयं पृथ्वी अस्मभ्यं सर्वं यच्छति। यथा माता अस्मभ्यं सर्वं यच्छति पोषणं च करोति, तथैव इयं भूमिः तस्य उदरे स्थापितं पोषकबलं तेन पोषकबलेन सा अस्मान् रक्षति। अर्थात् उदरे स्थापितं रसः, अन्नं, फलम्, औषध्यादि समुत्पन्नं यत्किमपि अस्ति तत्सर्वम् इयं भूमिः इयं पृथ्वी नैकजीवानां पोषणं करोति। सा पृथ्वी अस्माकं माता सत्यरूपेण सिद्धा भवति। मातृवत् इयं भूमि अस्माकं पोषणं करोति, संवर्धनं करोति, रक्षणं च करोति। अतः अहं तस्य पुत्रः अस्मि। वात्सल्येन सर्वं सा यच्छति। अतः मातुः रक्षा करणीया इति वेदे भूमिसूक्ते अथर्ववेदस्य सूक्ते यत् प्रतिपादितं भूमिः पुत्रो अहं पृथिव्याः, माता भूमिः पुत्रो अहं पृथिव्याः इति सिद्धं भवति। अतएव पर्यावरणस्य वेदे पृथ्वेः मातृवत् रक्षा करणीया। कृषिक्षेत्रे भूमि वर्तते, तत्र कीटनाशपदार्थस्य उपयोग न करणीयः। कारणं रासायनिकखाद प्रक्षेपेण भूमेः क्षमता, अन्नादि उत्पन्न क्षमता न्यूना भवति। तेन कारणेन जलमपि दूषितं भवति। जनसंख्या वृद्ध्यर्थम् औद्योगिकविकासः कृषिक्षेत्रे वैज्ञानिकता जनवृद्ध्यर्थं बहु तत्र निर्गच्छति अवकरः। यथा प्लास्टिक, रब्बर, चर्म उद्योगादि विषैलिक रासायनं कृषितः रासायनिकं खादः तत्सर्वं भूम्यां गत्वा अवाञ्छितपरिवर्तनं भवति। तेन जीवानाम् उपरि प्रभावः आपतन्ति। विभिन्नाः रोगाः समुत्पन्नाः भवन्ति। अन्ततो गत्वा हानिरेव भवति। अतएव वेदस्य वाक्यं स्मृत्वा भूमेः मातृवत् पालनं कर्तव्यं। भूमोपरि स्वच्छता, रासायनिक खाद्यपदार्थस्य अनुपयोगः करणीयः। विषयुक्तं धान्यकीटनाशार्थम् औषधस्य उपयोगः न कर्तव्यः। औद्योगिकक्षेत्रे निर्गतरसायनस्य भूमोपरि प्रक्षेपः, मलमूत्रादि बृहद्गर्ते भूमोपरि विसर्जनम् एतत् सर्वं भूमोपरि नैव करणीयं।
तेनैव भूमिगतपर्यावरणस्य रक्षा भविष्यति। पृथ्व्योपरि स्थितानां मानवानाम् अतिरिक्तप्राणिनां सर्वेषां जीवानां कल्याणं भविष्यति। विभिन्नाः रोगाः प्राणिषु मानवेषु अधुना दरीदृश्यन्ते, ते रोगाः नष्टाः भविष्यन्ति। मानवानां प्राणिनां जीवनं पुनः स्वास्थ्ययुक्तं भविष्यति। अधुना पृथ्व्योपरि यत् विषवमनं भवति तद् विषवमनम् अपि नष्टं भविष्यति इत्येव वेदस्य पृथ्वीसूक्ते पृथ्वीकृते सन्देशः पर्यावरणस्य विद्यते। अस्मिन् मन्त्रे एकस्मिन् मन्त्रे अपि उक्तं शुक्लयजुर्वेदस्य मन्त्रोऽयं वर्तते। भूरसि भूमिरस्य दितिरसि विश्वधाया विश्वस्य भुवनस्य धर्त्री पृथिवीं यच्छ पृथिवीं दृग्गुंह पृथिवीं माहिगुंसीः। भूमि समानं सुखदात्री। हे भूमिः, त्वम् इदं जगत् पुष्टं कुरु, धारणं च कुरु। तवोपरि स्थिताः जनाः प्राणिनः तव रक्षां कुर्वन्तु, अनुकूलाः ते भवन्तु। हे भूमिः, तव नाशं ते न कुर्वन्तु इति अस्य मन्त्रस्य सारांशो विद्यते। अधुना पर्यावरणस्य द्वितीयं तत्त्वम् अस्ति जलम्। जलं केन प्राप्तं भवति? तर्हि यदा वर्षा भवति तदा जलप्राप्तिर्भवति। पर्जन्यदेवः अस्माभिः स्वीकृतोऽस्ति। ऋग्वेदे पर्जन्यसूक्तम् अस्ति। ऋग्वेदस्य सप्तममण्डले पर्जन्यसूक्तम् आयाति। एवं शुक्लयजुर्वेदेऽपि पर्जन्यस्य कृते एकः मन्त्रः विद्यते। ऋग्वेदे यथा इदमापः प्रवहता वद्यं च मलं च जत अप्स्व अन्तरमृतमप्सुभे खजमपामुत प्रशस्तये देवा भजत वाजिनः। एवं शुक्लयजुर्वेदे अध्याय 9 षष्ठोऽयं मन्त्रः। अप्स्वन्तरमृतमप्सुभे खजमपामुत प्रशस्ति क्वस्वा भवत वाजिनः। देवीरापोजो उर्मिः प्रतुर्तिः ककुन्मान्वाजसास्तेन वाजगुस्सेतु। जले अमृतोपमगुणाः सन्ति, जले औषधीयगुणाः सन्ति। हे देवाः, तादृशजलप्रशंसां श्रुत्वा यूयम् उत्साहिनः भवतः। गीतायां भगवता श्रीकृष्णेन उक्तं यत् अन्नात् भवन्ति भूतानि, पर्जन्याद् अन्नसम्भवः, यज्ञात् भवति पर्जन्यः, यज्ञकर्मसमुद्भवः। गीता 3:4। सर्वे प्राणिनः अन्नात् एव समुत्पन्नाः भवन्ति। अन्नस्य उत्पत्तिर्वर्षाद्वारा एव भवति। वर्षायाः उत्पत्ति यज्ञद्वारा भवति। यज्ञः यथा विधि यज्ञकरणेन सृष्टेः सञ्चालनं योग्यरीत्या भवति। पर्यावरणस्य सन्तुलनं यज्ञेनैव सुचारुरूपेण प्रचलति। अत एव अथर्ववेदेऽपि उक्तं यत् ॐ विद्यासरस्य पितरं पर्जन्य भूरिधायसं पर्जन्यस्तु पिता वर्तते इति ऋग्वेदे उक्तमस्ति। अस्मिन् मन्त्रे पर्जन्यः अर्थात् जलं सर्वेषां जनानां पिता अस्ति। जलेन मानवस्य जीवनं योग्यं भवति, रोगरहितं भवति, शुद्धं बलयुक्तं च भवति। तेनैव मानवः जीवितो भवति। अत एव उक्तमस्ति यत् मानवस्य मरणं जलप्राप्तिर्न भविष्यति, तदा भविष्यत्येव। अत एव शुक्लयजुर्वेदे एकस्मिन् मन्त्रे प्रार्थना कृता अस्ति यथा दिव्यावृष्टिः सचताम् अस्यां भूमोपरि दिव्यवृष्टिर्भवतु, निकामे निकामेनः पर्जन्यो अभिवर्षतु, सर्वत्रैव वृष्टिर्भवतु। एकस्मिन् मन्त्रे उक्तमस्ति षण्णो देवीरभिष्टय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः। इदं कल्याणकारकं जलम् अस्मान् तृप्तिं यच्छतु। इदं जलम् अस्माकम् अरिष्टं रोगं च नाशं करोतु इति उक्तमस्ति। एकस्मिन् मन्त्रे तदपि उक्तमस्ति आपो इष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षुषे। हे सुखकारी जलं, त्वं रमणीयस्थलं दृश्यम् अस्मान् दर्शय, दिव्यदृष्टिः अस्मभ्यं प्रयच्छ। जलस्य कृते मन्त्राः बहवः सन्ति, वरुणसूक्तमपि अस्ति। अतः मानवजीवने जलस्य महत्त्वमस्ति। अस्माकं देशः कृषिप्रधानदेशोऽस्ति। जलेनैव कृषिर्भवति,
जलेनैव उद्योगादि भवति, जलेनैव विद्युत् प्राप्तिर्भवति, जलेनैव औषध्यादि फल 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 पुष्पादि वृक्षादि प्राप्ताः भवन्ति। अतः अस्माकं जीवने जलस्यैव प्राधान्यम् अस्ति। अतः जलस्य सुरक्षाकरणेन अस्माकं जीवनस्य सुरक्षा भविष्यति। जलस्य सुरक्षा कथं करणीया, तस्य जलस्य स्वच्छतायाः उपरि अस्माभिः अवधानं देयं। तदर्थं विविधोपायाः प्रदर्श्यन्ते, येन जलतत्त्वरूपं पर्यावरणस्य महत्त्वघटकस्य संरक्षणं स्वच्छता भवेत्, मालिन्यं कुरूपं विकृतं च न भवेत्। एतदर्थं शुक्लयजुर्वेदस्य संरक्षणार्थं शुद्धजलस्य संरक्षणार्थं तडागस्य सरोवरस्य कूपवापीनां निर्माणं भवतु। यत्र तडागः सरोवरः नद्यादि सन्ति तत्र अवकरः कच्चरः न स्थापनीयः। कारणं वायुद्वारा सर्वम् अवकरं जले एव पतति। तेन जलं मलिनं दूषितं च भवति। मानवानां स्वभावः अस्ति जले एव सर्वं क्षिपति। यथा पूजादिकं कृत्वा पत्र पुष्पादि लतादि तत्रैव क्षिपति। पशूनां मलादिकं तडागे एव नद्या तटे एव वयं स्थापयामः। तेनापि जलस्य मलिनता भवति। तदपि नैव करणीयं। वस्त्रक्षालनार्थं वयं तत्रैव गच्छामः। फेनलस्य प्रयोगः वयं कुर्मः। तेनैव जलस्य दूषणं भवति। औद्योगिकीकरणेन परिणामस्वरूप उद्योगयन्त्रालयस्य पर्याप्तमात्रेण वृद्धिर्अधुना दरीदृश्यते। यन्त्रालये बृहद् तेषु यन्त्रालयेषु समुत्पन्नम् अवशिष्टं पदार्थम् अवकरः कच्चरः रसायनादिक अपशिष्टादि प्रवाहरूप दुर्गन्धयुक्त प्रवाही विषयुक्तं केमिकल एसिड इत्यादि तत्सर्वं दूषित जलं नद्याम् एव सम्मिलितं भवति। अधिकांश यन्त्रालयम् औद्योगिकक्षेत्रं नद्या तटे वा तडागतटे वा समुद्रतटे सरतटे निकटे एव स्थितं वर्तते। जनसंख्यानां वृद्धिकारणेन मलमूत्रादीनाम् अपि विसर्जनं जले एव अस्माभिः क्रियते, प्रवाह्यते। ग्रामस्य वा नगरस्य दूषितं जलं नलिका द्वारा नद्यां तडागे कूपे वा एवम् आयाति। शुद्ध जलस्य प्राप्तिर्न भवति। तस्य मिश्रणं शुद्ध जले तस्य दूषितं जलं मिश्रणं भवति। समुद्रेषु परमाणु विस्फोटनेन जलं दूषितं भवति। जलजन्तूनां मरणं भवति। जलं दूषितं भवति। तादृशम् अस्माभिः न कर्तव्यं। जलस्य स्वच्छता विषये जनजागृति करणीया। सर्वेभ्यः जनेभ्यः जलरक्षार्थं विविधोपायाः प्रदर्शनीयाः। वेदेषु जल प्रदूषणस्योपरि प्रकाशः कृतोऽस्ति। यथा भवनस्य समीपे एव शुद्ध जलस्य जलाशयः स्थापनीयः। यथा इमा आपः प्रभराम्य यक्ष्मनाशनीः ग्रहनुपप्रसीदाम्यमृत्ने सहाग्निना। अर्थात स्वच्छ प्रकारकं जलं रोगरहितं रोगनाशकं वयं गृह्णामः आनयामः। शुद्ध जलपानकरणेन अहं मृत्युतः दूरे गमिष्यामि। अन्नं घृतं दुग्धादि पदार्थस्य वृद्धिं मम गृहे अहं करिष्यामि। तादृशगृहे वयं निवसामः इति प्रतिपादितम् एकस्मिन् मन्त्रे। ऋग्वेदस्य एकस्मिन् मन्त्रे लिखितमस्ति, शुद्धं जलं मानवेभ्यः दीर्घायु प्रदानं करोति, प्राणस्य रक्षां करोति, कल्याणकारी तज्जलम् अस्ति। तादृशम् अस्मिन् मन्त्रे प्रतिपादितम् अस्ति। सन्नो देवीरभिष्टय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः। शुक्लयजुर्वेदस्य एकस्मिन् मन्त्रे उक्तमस्ति, सुखमय जलं कल्याणमय दिव्यजलम् अस्माकं कल्याणकारकम् अभिष्टकारकं रक्षाकारकं भवतु। इदं जलम् अस्माकं रोगशमनम् एवं अनिष्टस्य शमनं करोतु। अस्माकम् उपरि सुखस्य समृद्धेः वर्षां करोतु। ऋग्वेदे एवं शुक्लयजुर्वेदे एकस्मिन् मन्त्रे उक्तमस्ति यत् तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जन यथा चनः। हे जलं, त्वम् अन्न प्राप्त्यर्थम् अति उपयोगी अस्ति। तवोपरि मानवानां जीवनं नाना प्रकारकाः औषध्यः वनस्पतयः वृक्षाः लताः अन्नादि पदार्थाः भक्ष्य भोज्य सामग्र्यः
निर्भराः सन्ति। हे जलं त्वम् औषधिरूपम् असि। अतएव जलस्य रक्षा करणीया, जलदूषणं न करणीयं। जलं जीवनमस्ति, तस्य सुरक्षार्थं यत्नः करणीयः। जलदूषितं नैव करणीयम्। अधुना वेदे वायोः रक्षार्थं किम् अस्ति? वायुप्रदूषणस्य कृते वेदे किं लिखितमस्ति? वायोः प्रदूषितं मा करोतु। अधुना औद्योगिकक्रान्तिः अस्माभिः कृता, तस्मात् चिम्नी द्वारा धूमः निर्गच्छति। यातायातवाहनानां वृद्धिर्दृश्यते। तेषु वाहनेषु मलिन कृष्ण वर्णयुक्त धूम्र निर्गच्छति। एलपीजी गैस गृहे गृहे वर्तते। तस्य नलिकासु छिद्रं भवति। तेषु छिद्रेषु गैस निर्गच्छति। विवाहादि धार्मिकोत्सवोपरि अस्माभिः विस्फोटादि क्रियते, अर्थात् फटाकडा इति उच्यते। विस्फोटादि द्वारा विषयुक्तं धूम्रः निर्गच्छति। तत्सर्वं वायु दूषितं करोति। तादृशं वायु अस्माकं श्वासे गच्छति। तत्र शरीरे विषयुक्त वायुद्वारा विविधाः रोगाः समुत्पन्नाः भवन्ति। कासजनितरोगाः, फेप्साजनितरोगाः, श्वासजनितरोगाः समुत्पन्नाः भवन्ति। अतः एव वेदेषु वायुप्रदूषणं नैव करणीयम् इति प्रतिपादितमस्ति। एकस्मिन् मन्त्रे यथा सन्नो वाताः पवताग्दुसन्नस्तपतु सूर्यः सन्नाः कनिक्रदद्देवाः पर्जन्यो अभिवरेखतु। वायुः अस्माकं कल्याणं करोतु, सूर्यः तापं यच्छतु, तप्तः सूर्यः वायोः स्वच्छीकरणं करोतु, पर्जन्यदेवः बृहद्ध्वनिं कृत्वा वर्षां कृत्वा वायोः शुद्धीकरणं करोतु। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नो ते हनाकं महिमानः सचन्त यत्र पूर्वे सद्याः सन्ति देवाः। अस्मिन् मन्त्रे यज्ञकरणस्य सदुपदेशः प्रदत्तोऽस्ति। यज्ञद्वारा, यज्ञ आहुतिद्वारा वायोः शुद्धीकरणीया। वायुमध्ये विषयुक्त जन्तु बैक्टेरिया अस्माभिः उच्यते, तस्य नाशः यज्ञस्य धूम्रेण भवति। वायोः सुगन्धितं च भवति, शुद्धं च भवति। भोपाल गैस दुर्घटना तस्य दृष्टान्तम् अस्ति। तस्य एकस्मिन् गृहे अग्निहोत्रादि यज्ञः प्रतिदिनं जातमासीत्। तत्र निवासितजनानां रक्षा जाता, अन्यत् सर्वे जनाः मृताः आहताः। अतः वायोः शुद्धीकरणस्य वेदे सर्वश्रेष्ठोपायः प्रदर्शितोऽस्ति। यज्ञः करणीयः। अग्निहोत्रादि कार्यं वैदिकाः प्रतिदिनं कुर्वन्ति स्म। तेनैव वायोः शुद्धीकरणं ते कृतवन्तः। वृष्टिर्भविष्यति, वायोः शुद्धिर्भविष्यति। अतः एव बहवः रोगाः स्वयमेव नष्टाः भविष्यन्ति। अतः एव यज्ञः प्रतिदिनं वायुशुद्ध्यर्थं कर्तव्यम् इति वैदिकऋषिभिः प्रागेव सर्वं वायोः शुद्धीकरणविषये प्रतिपादितम् अस्ति। वेदे ध्वनिप्रदूषणस्य कृते उक्तमस्ति। मन्त्रपाठः, भजन कीर्तनं, पुराणपाठः करणेन, ओंकार उच्चारणेन, मङ्गलध्वनेः उच्चारणेन रोगनिवृत्तिर्भवति। सङ्गीतशास्त्रीयश्रवणेन रोगनिवृत्तिर्भवति इति वैज्ञानिकैः सिद्धं कृतमस्ति। किन्तु अधुना डीजे वादनं, टीवी चालनं, रेडियो ट्रांजिस्टर उच्चध्वनि श्रवणम्, उत्तरायणस्य दिने स्थले स्थले बृहत् स्पीकर ध्वनिवर्धन यन्त्रं स्थापयित्वा चलचित्रगीतश्रवणम् अधुना अनिवार्यरूपं जातम् अस्ति। लग्नादि उत्सवे ध्वनिवर्धन यन्त्रं स्थापयित्वा गीतं श्रुत्वा नृत्यादि करणम् अनिवार्यं सञ्जातम् अस्ति। तेन ध्वनिप्रदूषणेनापि मानसिकरोगाः समुत्पन्नाः भवन्ति। कर्णयन्त्रं स्थापयित्वा, अर्थात् हैंडस्प्रे, गीतश्रवणं न कर्तव्यं। कारणं ध्वनिप्रदूषणेनापि कर्णरोगाः उत्पन्नाः भवन्ति, मनोविकृतिर्भवति, मस्तकस्य पीडा, बीपी, उच्चरक्तचापः, अनिद्रा, विविधाः रोगाः भवन्ति। ध्वनिप्रदूषणस्य निवृत्ति अर्थे वेदे लिखितमस्ति। यथा अधिकतीव्रध्वनिः, उच्चध्वनिः न श्रवणीया, तादृशी ध्वनिः संहारिणी वर्तते। तस्मात् दूरे एव गन्तव्यम्। वार्तालापकरणे अपि स्वल्पा मधुरध्वनिः प्रयुज्य, यथा मा भ्राता भ्रातरं दीक्षन्मा स्वसारमुत स्वसा
समञ्चस्व व्रता भूत्वा वाचं वदथ भद्रया जिह्वाया अग्रे मधुमे जिह्वा मूले मधुमू मधुलकम ममेदः कृतावासो मम चित्तमुपायति। अर्थात परिवारे अस्माभिः परस्परः द्वेषं न क्रियते, वार्तालापे एकमतं स्थापयित्वा परस्पर वार्तालापादि शीतलतया मधुरवाण्या भद्रपुरुषसमानं वार्तालापः करणीयः। जिह्वातः शब्दाः सर्वथा मधुरशब्दाः एव निर्गच्छेयुः। भगवतः आराधना भजने पूजने कीर्तने मधुरता आगच्छेत्। मम चित्ते मधुरता तिष्ठेत्। तीव्र ध्वनि उच्च ध्वनि कर्कश ध्वनि न आगच्छेत्। मम कर्मणि निश्चयेन एतत् सर्वं निवसेत्। शुक्लयजुर्वेदेस्तु एकस्मिन् मन्त्रे शान्तिमन्त्रे बहु प्रसिद्धोऽयं मन्त्रः सर्वत्रैव शान्तिर्भवतु ध्वनिप्रदूषणादि कुत्रापि मास्तु इति एकस्मिन् मन्त्रे उक्तमस्ति। यथा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। सर्वत्रैव शान्तिर्भवतु कुत्रापि प्रदूषणं मास्तु, ध्वनि प्रदूषणं मास्तु, सर्वत्रैव शान्तिर्भवतु। साक्षात् शान्तिः अस्माकं कृते शान्तिरूपा भवतु इति अस्मिन् मन्त्रे प्रदर्शितम् अस्ति। अतएव वेदे ध्वनि प्रदूषणं नैव कर्तव्यं, शान्ति सर्वत्रैव स्थापनीया। एवं मधुवाता रेतायते मधुक्षरन्ति सिन्धवः माध्विर्नः सन्त्वौषधीः। वाचा अपि मधुरा भवतु, ध्वनिरपि मधुरो भवतु। वेदस्य घोषः यत्र भवति, वेदमन्त्राणां यत्र ध्वनिर्भवति, तादृशी ध्वनिः कल्याणकारिणी ध्वनिः कारिणो वेदघोषः सर्वत्रैव भवतु इति अत्र ध्वनिप्रदूषणार्थम् उक्तमस्ति। अतएव ध्वनिप्रदूषणं नैव कर्तव्यं, तेनैव पर्यावरणस्य रक्षा भविष्यति, रोगरहितं मानवजीवनं भविष्यति। अधुना अन्न पर्यावरणस्य कृते वेदे लिखितमस्ति शुद्धम् अन्नं प्राप्तं भवतु। दूषितान्न भक्षणम् अपि नैव करणीयं। शुद्धं सात्विकम् अन्नं भक्षणीयं, दूषितान्नं नैव भक्षणीयम्। अधुना अस्माभिः विलोक्यते हाइब्रिड्, तस्य प्रयोगः बहु भवति। रासायनिक खाद तस्यापि प्रयोगो बहु भवति। सम्मिश्रणं धान्ये बहु भवति। कंकणादि एवं कृत्रिम धान्यम् अपि जनाः तत्र निर्माणं कुर्वन्ति। निर्माणं कृत्वा तत्सर्वं मिश्रणं जनाः कुर्वन्ति। मिश्रणकरणेन अधिकधनलाभो भविष्यति, किन्तु जनानां स्वास्थ्य हानिकारकं, स्वास्थ्यं दूषितं भविष्यति। अतः एव शुद्धं भक्षणीयं, शुद्धान्नं भक्षणीयं। वेदे उक्तमस्ति, वेदे तु धान्यानां नामानि आयाति यथा व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खलवाश्च मे प्रियंगवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जगनेन कल्पन्ताम्। अत्र धान्यानां नामानि स्थापितानि सन्ति, तानि धान्यानि एव भक्षणीयानि। एवं धान्यमसि दिनुहि देवान् प्राणायत्वो दानायत्वा व्यानायत्वा दीर्घामनुप्रसीतिमायुखे धान देवो वः सविता हिरण्यपाणिः प्रतिगमनात् छिद्रेण पाणिना चक्षुखे त्वा महीनां पयोसि योग्यं धान्यं भक्षणीयं। विषयुक्तं रासायनिक प्रक्रिया यस्योपरि धान्यस्योपरि संजाता वर्तते तादृशं विषयुक्तं धान्यं न भक्षणीयं। जंक फूड न भक्षणीयं। प्राकृतिकं फलं पुत्र पुष्पं पत्रं धान्यम् एतत् सर्वं भक्षणीयम्।
शुद्धं सात्विकम् अन्नं भक्षणीयं तदर्थमपि वेदे बहु बहु उक्तमस्ति। अधुना उपसंहारं करोमि अहम्। अन्ते च मया अत्र पर्यावरणस्य मुख्यघटकपदार्थाः संगृहीताः सन्ति। यथा पृथ्वी, जलं, वायु, ध्वनि, अन्नं। तस्य महत्त्वं मानवजीवने कथमस्ति, तस्य दूषणेन मानवजीवने किं किं सम्भवति, तस्य दूषणं केन प्रकारेण वयं दूरकर्तुं समर्थाः भवामः, पर्यावरणस्य रक्षा कथं करणीया इति सर्वं प्रदर्श्य विरमामि। नमामि। जयतु संस्कृतं, जयतु भारतम्। नमो नमः।